अस्त्युत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराज पूर्वः पर्वतो यनिधिव गाह्य स्थितः पृथिव्या इव मानदण्ड यं सर्वशैलाः परिकल्प्य वत्सं मेरोस्थिते दोग्धरिदोह दक्षे भास्वन्ति रत्नाः निमहुः सदिश्च पृथुपदेष्टां दुदुहुर्धरित्रीम् अनन्तरत्नः प्रभवस्य यस्य हिमं न सौभाग्यविलोपि जातम् एको हि दोषो गुणसन्निपाते निमज्जतीन्द्रो किरणेष्वाङ्कः यश्चाप्सरोभिः ब्रह्ममण्डनानां सम्पादयित्रीं शिखरैर्बिभरति बलाः कच्छेदविभक्तरागाम् अकालसन्ध्यामिव धातुमत्ताम् आमेखलं सञ्चरतां घनानां छायामदसानुगतां निषेव्य उद्वेजिताभीष्टवीराश्रयन्ते शृङ्गाणि यस्याः तपवन्ति सिद्धाः पदं तुषारः श्रुतिधौतरक्तं यस्मिन्न दृष्ट्वा पिहतः द्वीपानां विदन्ति मार्गं नखरन्ध्रमुक्तेर्मुक्ता फलैके शृणां किराताः न्यस्ताक्षराधाः तुरसेन यत्र भूर्जत्वच कुञ्जरबिन्दुसोणा रजन्ति वेद्याः धरसुन्दरीणाम् अनङ्गलेखक्रिययोपयोगम् यपूरयन् कीचकरन्ध्रभागान् दरिमुखोत्थेन समीरणेन उदगास्यतामेच्छति किन्नराणां तान् प्रदायित्वमिवोपगन्तुम् कपोलकण्डो करिभिर्विनेतुं विघट्टितानां सरलद्रुमाणां यत्र श्रुतक्षीरतया प्रसूतः सानूनिगन्धसुरभिः करोति वने चराणां वनितासखानां दरिगृहेत्सङ्गनिसक्तभास भवन्ति यत्रो सदयोरजन्याम् अतैलपूरा सुरतप्रदीपाः उद्वेजयत्यङ्गुलिपाष्णिभागान् मार्गे शिरीभूतहिमेऽपि यत्र न दुर्वः श्रोणिपयोधरात्रा विन्दन्ति मन्दां गतिमस्वमुख्यः दिवाकराद्रक्षतियो गुहासु लीनमदिवाभीतमिवान्धकारं क्षुद्रेऽपि नूनं शरणं प्रपद्ये मम त्वमुच्चैः शिरसां सतीव लाङ्गूलविक्षेपविसर्पि शोभैः ऋतस्ततश्चन्द्रमरीचिघोरैः यस्यार्थयुक्तं गिरिराजशब्दं कुर्वन्ति बालव्यसनैश्चमर्यः यत्रांशुकाक्षेपविलज्जितानां यदृच्छया किं पुरुषाङ्गनानां दरिगृहद्वारविलम्बिबिम्बास् स्थिरस्करण्यो जलदा भवन्ति भागीरथी निर्झरसीकराणाम् ओढामुहुकं पितदेवदारुः यद्वायुरन्वेष्टमृगैः किरातैः रहस्यव्यते भिन्नशिखण्डिबर्हः सप्तर्षिहस्ताः वचितावशेषा ण्यधो विवस्वान् परिवर्तमानः पदमानि यस्याः ग्रसरोः रुहाणि प्रबोधयत्यूर्ध्वमुखैर्मुखैः यसाङ्गयोनिः त्वमवेक्षयस्य सारमधरित्रीः धरणः चमं च प्रजापतिकल्पितयज्ञभागं शैलाधिपत्यं स्वयमन्वतिष्ठत् समानसिं मेरुसख पितॄणां कन्यां कुलस्य स्थितये स्थितिज्ञः मेना मुनीनामपि माननीया आत्मानुरूपं विधियोपमेमे कालक्रमेणाथ तयो प्रवृत्ते स्वरूपयोग्ये सुरतः प्रसंगे मनोरमं यौवनमुद्वहन्त्या गर्भो भवदभूधरराजपत्न्याः असूतसानाः गवदुपभोग्यं मैनाकमं भूः निधिमहद्मसख्यं क्रुद्वेऽपि पक्षः च्युतिवेत्र सत्राव अभेदनाज्ञं कुलिसच्छतानाम्
अथावमानेन पितुप्रयुक्ता दक्षस्य कन्या भवपूर्वपत्नी सती सती योगविश्रेष्टदेहा तां जनमनि शैलवधू प्रपेदे सा भूधराणाः मदिपेन तस्यां समाधिमत्याः मुदपादिभव्या सम्यक् प्रयोगाद् परेक्षतायां नेता विवोत्साहगुणेन सम्पत् प्रसन्नदिक्पान् सुविभिक्तवातं शङ्खस्वनानन्तरपुष्पवृष्टिः शरीरिणां स्ताः वरजङ्गमानां सुखाय तज्जन्मदिनं बभूव तया दुहित्राः सुतरां सवित्री स्फुरत्प्रभामण्डलया चकासे विदूरभूमिर्नवमेघशब्दाद् उद्भिन्नया रत्नशलाखयेव दिने दिने सा परिवर्धमाना लब्धोदया चान्द्र मसीवलेखा उपोषलावण्यमयान् विशेषान् ज्योत्सान्तराणीव कलान्तराणि तां पार्वतीत्याह विजनेन नाम्ना बन्धुप्रियां बन्धुजनो जुहाव उमेति मात्राः तपसो निषिद्धा पश्चादुमाख्यां सुमुखी जगाम महीभृतपुत्रवतोऽपि दृष्टेस्तस्मिन् पत्ये न जगाम तृप्तिम् अनन्तपुष्पस्य मधुर्हिच्युते द्विरेफमाला सविशेषसङ्गा प्रभामहत्याः शिखयेव दीपस्त्रिमार्ग एव त्रिदिवस्य मार्ग संसारवतेव गिरा मनीषी तया सपूतश्च विभूषितश्च मन्दाकिनी सैः कतवेदिकाभिः साकन्दुकैकृत्रिमपुत्रकैश्च रेमे मुहुर्महद्यगताः सखीनां क्रीडारसं निर्विशतीव बाल्ये तां हंसमालाः शरदिव गङ्गा महोषधिं नक्तमिवात्मभासः स्थिरोपदेशामुपदेशकाले प्रभेदिरे प्राक्तनजन्मविद्याः असंवृतं मण्डनमङ्गयष्टेरनः सवाक्यं करणं मदस्य कामस्य पुष्पः व्यतिरिक्तमस्त्रं बाल्यात् परं साथवयप्रपदे उन्मीलितं तु लिक एव चित्रं सूर्यांशु निर्भिन्नमिवारविन्दं बभूव तस्याश्चतुरस्रशोभी वपुर्विभक्तं नवयौवनेन अभ्युन्नताङ्गुष्ठनखप्रभाभिर्निक्षेपणाद्रागमिवो गिरन्तो आजहूर्तोस्तः चरणौ पृथिव्यां स्थलारविन्दश्रियमव्यवस्थाम् सा राजहंसैरिव सन्नताङ्गी गतेषु लीलाञ्चितविक्रमस्य व्यनीयत प्रहत्युपदेशलोब्धैरादित्सुभिर्नूपुरसिञ्चितानि वृत्तानुपूर्वे चनचातिदीर्घे जङ्घे शुभे श्रेष्ठवतः स्तदीये शेषाङ्गनिरमाणविदौ विधातुर्लावण्य उत्पाद्यैवासयत्नः नागेन्द्रहस्ताः त्वचिकर्कसत्वादेकान्तशैत्याः कदलीः विशेषा लब्धापि लोके परिणाहि रूपं जातास्तदुर्वोरुपमानबाह्या एतावतानन्वनुमेयशोभी काञ्चीगुणस्थानमनिन्दितायाः आरोपितं यद् गिरिशेन पश्चाद् अनन्यनारी कमनीयमङ्कं तस्या प्रविष्टाः नतनाभिरन्ध्रं राजतन्वी नवलोमराजी निविमतिक्रम्यसिते तरस्य तन्मेखलामध्यमणिरिवारचिः मध्येन सावेः दिविलग्नमध्या वलित्रयं चारुबभारभाला बाला आरोहणार्थं नवयौवनेन कामस्य सोपानमिव प्रयुक्तम् अन्योन्यमुत्पीडयदुत्पलाख्यास्तनद्वयं पाण्डु तथा प्रविडदं मध्ये यथा स्याह मम मोखस्य तस्य मृणालसूत्रान्तरमप्यलभ्यम् शिरीजपुजपाः दिक्सौ कुमार्यौ बाहू तदीयाः बितिमिः वितर्क पराजितेनाः पिकृतो हरस्य यौ कण्ठपाशौ मकरध्वजेन
कंठस्य तस्याः स्तनबन्धुरस्य मुक्तः कलापस्य च स्थलस्य अन्योन्यशोभाः जननः बभूव साधारणो भूषणभूष्य भावः चन्द्रं गता पद्मगुणः न भुङ्क्ते पदमाश्रिता चान्द्रमसीमभिख्याम् उमामुखं तु प्रतिपद्य लोलां द्विसंश्रयां प्रीतमवापलक्ष्मीः पुष्पं प्रवालोपयितं यदि स्यान् मुक्ता फलं वा स्फुटभिः द्रुमस्तं ततो न कुर्याद् विशदस्य तस्यास्ताम्रौष्टपर्यस्तरुचस्तिमस्तिमैस्यः स्वरेण तस्यामृतश्रुतेव प्रजलपितायामविजात वाची अप्यन्नपोष्टः प्रतिकूलशब्दा श्रोत्रवितन्त्रीर्वताड्यमाना प्रवातनीलोत्पलनिर्विशेषमधीरविप्रेक्षितमायताक्षा तया गृहीतं नुमृगाङ्कनाभ्यस्ततो गृहीतं नुमृगाङ्कनाभिः तस्या शलाकाञ्जननिर्मितेव कान्तिभ्रुवोरायतलेखयोर्या तां वीक्षलीलाः चतुराः मनङ्गः स्वचापसौन्दर्यमदं मुमोच लज्जातिरश्चाहं यदि चेतसि स्याद संशयं पर्वतराजपुत्र्या तं केशपाशं प्रसमीक्ष्य कुर्यु बालप्रियत्वं शिथिलं चमर्यः सर्वोपमाद्रव्यसमुच्चयेन यथा प्रदेशं विनिवेशितेन सा निर्मिताभिः स्वसृजाः प्रयत्नाद् एकस्तसौन्दर्य दृक्षयेव तां नारदः कामचरः कदाचिद् कन्यां किल प्रेक्ष्य पितुः समीपे समाधिदेशैकवधूं पवित्रीं प्रेम्णा शरीरार्धहरां हरस्य गुरुप्रगल्भेऽपि वयस्यतो स्यात्तस्थो निवृत्तान्यवराभिलाषः ऋते कृशानोर्न हि मन्त्रपूतम् अर्हन्ति तेजास्य पराणि हव्यम् अयाचितारं न हि देवदेवम् अदृशुतां ग्राहयितुं ससाक अभ्यर्थनाभङ्गभयेन साधुर्माद्यस्तमिष्टेऽप्यवलभ्यतेऽर्थे यदैव पूर्वे जनने शरीरं सादक्षरोषाद् सुदतिः ससर्ज तदा प्रवृत्तेव विमुक्तसङ्ग पतिपशूनां परिग्रहो भूत् सकृत्यवासास्तपसे यतात्मा गङ्गाप्रवाहोच्छितदेवदारु प्रस्थं हिमाद्रेः मृगनाभिगन्धी किञ्चित् क्वणन् किन्नरमध्युवासः गणानमेरुः प्रसवावतंसा भूर्जत्वच स्पर्शवतीः दधाना मनशिलाभिः छुरिताः निषेदुः शैलेः अनद्येषु शिलातलेषु तुषारसङ्गात् शिलाखुराग्रैः समुल्लिखन्दर्पकलः ककुद्यान् दृष्ट कथञ्चिद् गवयेः विविघ्नैर्षोडशिगध्वनिरुन्धनादः तत्राग्निमाधाय समिद्धं स्वमेव मूर्त्यहन्तरमष्टमूर्ति स्वयं विधाता तपसः फला